नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगत्तारिणी त्राहिदुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते ज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देविविस्तारदात्री नमस्ते स्ते जगत्तारिणि त्राहि दुर्गे अरुण्ये रणे दारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देविनिस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे अपारे घोरे विपत्सागरे मज्जतां देहभाजा त्वमेका गतिर्देवि निस्तारहेर्तु नमस्ते दुर्गे नमश्चण्डिके चण्डदुर्दण्डलीला समुत्पण्डिता खण्डिता शेषशत्रो त्वमेका गतिर्देवि नमस्ते जगत्तारिणी त्राहि दुर्गे त्वमेवागभावा धृता सत्यवादी न जाता जिता इडापिङ्गला तं नमस्ते जगत्तारिणी त्राहि दुर्गे नमो देवी दुर्गे शिवे भीमनादे सरस्वत्यरुन्धत्यमोघस्वरूपे विभूतिशचित्कालरात्रिसति त्वम् नमस्ते जगत्तारिणी त्राहि दुर्गे शरणमसि सुराणां सिद्धविद्याधराणां मुनिदनुजपशूनां दस्युभिस्त्रासितानां द्रुपतिपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवी दुर्गा प्रसीदा इदं स्तोत्रमया प्रोक्तमापदुद्धारहेतुकम् त्रिसन्ध्यमेकसद्यं वा पठनोद्धारसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले स सर्वं दुष्कृतं त्यक्त्वा प्राप्नोति परमं पदम् पठनादस्य देवेशि किं भूतले तव राजमिदं देवी संक्षेप्तात्यधीतं मया इति दुर्गापादुद्धारकस्तोत्रं सम्पूर्णम्